विविधं गच्छत्यजुपरागवशादिति व्यञ्जनम् इत्यादि विषयाणां प्रत्यक्षम् उपस्थापनं कृतवन्तः इति अत्यन्तं रमणीयम् अनन्तरम् उत्साहवर्धकं च। एवमेव अत्यन्त सरलया भाषया बहु हासरसेन सह एतं महत्त्वपूर्णं विषयम् उपस्थापितवान् रामसुब्रह्मण्यं महोदयः। तत्र एप्लिकेशन् ऑफ साइंस एंड टेक्नोलॉजी इति विषये, नेगेटिव एमिशन टेक्नोलॉजी इति विषये, विविधानां वैज्ञानानां विषये, शास्त्राणां विषये च सारगर्भं प्रतिपादनम् उपस्थापनम् अभवत् रामसुब्रह्मण्य महोदयस्य। इदानीम् अस्मत्मित्रेण ज्येष्ठमित्रेण बलदेवानन्दसागर महोदयेन तत्र स्थूलरूपेण यदा भारतीय विज्ञानपरम्परा इति विषये स्थूलरूपेण तेषां तत्र प्रतिपादनं जातं, पर समयाभावात् तेषां स्थूलविषयस्य सूक्ष्म निरीक्षणं कर्तुम् अवसरः समयः न प्राप्तः इति अध्यक्षरूपेण क्षमां याचे। तत्रापि विशेषतया महोदयः पी.वी. काणे महोदयस्य उल्लेखं कृतवान्। अस्मिन् सन्दर्भे अहं द्वित्रि सूचनाः पायिण्ट्स् अहं भवतां पुरतः वक्तुमिच्छामि। भारतस्य विज्ञानपरम्परा इति दीर्घा वयं जानीमः, तद् महोदयः तत् सूचीं दर्शितवान्, तद् वयं स्मरामः। तत्र महत्त्वपूर्णविषयः बलदेवानन्दसागर महोदयेन कुत्र कुत्र विज्ञानसम्बन्धी सूचनाः सन्ति इति तस्यापि उल्लेखं तत्र कृतवान् इति तद् अत्यन्तं महत्त्वपूर्णं, यदा वयमपि पुनः तस्मिन् विषये अधिकं चिन्तयितुं शक्नुमः इति। कालः कियान् परिवर्तितः इत्यस्य संस्कृतविज्ञानसम्बन्धे कालस्य परिवर्तनेन विचारपरिवर्तनं कियत् जातमिति पैराडैम् शिफ्टिंग इति एकम् उदाहरणं वदामि। 8-9 वर्षेभ्यः पूर्वं मुम्बैनगरे भारत विज्ञान साइंस कांग्रेस् इति यद् भवति स्म, तत्र कविकुलगुरु यत्र इदानीम् अहम् उज्जयिन्यां कुलपतिः अस्मि, पूर्वम् अहं कालिदासविश्वविद्यालये आसं राम्टेक् मध्ये। तत्र वयं महता प्रयत्नेन एक सेशन् स्थापितवन्तः। टेक्नोलॉजिकल एन्शियंट टेक्नोलॉजी इन संस्कृत लिटरेचर इति एक विषयः, एक विशेषसत्रम् आयोजितवन्तः। साइंस कांग्रेस् क्षेत्रे संस्कृतज्ञानां प्रवेशोऽपि नासीत् तस्मिन् काले, 10 वर्षाणि जातानि स्युः इदानीं। तत्र किञ्चित् तस्य समन्वयकरूपेण कार्यं कर्तुं ममापि अवसरः प्राप्तः। तत्र तद् यदा तस्य ब्रोशर् निर्गतं, कार्यक्रमस्य ब्रोशर् यदा बहिरागतं, फ्लयर् आगतं, द्वितीय दिवसात् आरभ्य नेशनल चैनल्स मध्ये वार्ता प्रसृता। किं भवति, भारतीय साइंस कांग्रेस् मध्ये साइंस कांग्रेस् इत्यस्य भगवाकरणम् इति, इत्युक्ते ते एक्सेप्ट् कर्तुमपि न शक्नुवन्ति स्म। कैप्टन बोर्डस् इति एकः वैमानिकः मिलिटरी मध्ये कार्यं करोति स्म, सः भारतीय व्योमयान विषये तत्र एकं पेपर् प्रेसेंट् करोति इति आसीत्। तस्मिन् विषये महती चर्चा जाता। अनन्तरं विषयः आश्चर्यमस्ति, टीवी न्यूस् चैनल्स् नेशनल चैनल्स् मध्ये चर्चा, विज्ञानम् इत्यत्र भवन्तः भगवाकरणं करोति इति, सफ्रनैसेशन् इति यत्किमपि वदति, तत् टेक्निकल टर्म्स् अहं न जानामि। तर्हि तत्र ये चर्चां कुर्वन्ति, जो चर्चा कर रहे हैं वो तो कभी संस्कृत पढ़ा नहीं है, उनको संस्कृत के बारे में आ ई अभी वो जानते नहीं है, न टेक्नोलॉजी जानते हैं। ये चर्चा करने वाले मजदूर रहता है टीवी में आकर, ये मजदूर लोग चर्चा शुरू किया कि ये भगवाकरण कर रहे हैं, ऐसा है वैसा है करके। एतद् 10 वर्षाणां पूर्वतन चर्चा अस्ति। परन्तु 10 वर्षानन्तरं वयम् इदानीं पश्यामः, भारते सर्व प्रौद्योगिकी क्षेत्रेषु टेक्निकल इंस्टिट्यूशन्स मध्ये भारतस्य सर्व IITs मध्ये संस्कृतम् इदानीम् एकः विषयः जातः। पश्यतु, कालस्य परिवर्तनं पश्यतु, पैराडैम् विचारधारा परिवर्तनं पश्यतु कथं भवति इति। एतद् अस्माकम् उपलब्धिः। तत्र विशेषतया प्रौद्योगिक संस्थानां, यदा एतस्य नचिकेत महोदयानां, रामसुब्रह्मण्य महोदयानां तादृशानां प्रयत्नः, तेन सह कार्यं कृतवतां संस्कृतज्ञानां प्रयत्नः, एतस्य उभयोरपि फलमस्ति। इदानीं 10 वर्षानन्तरं वयं भारतीय विज्ञान परम्परा इति विषये सधैर्यं गर्वेण वयम् इदानीं वक्तुं शक्नुमः। इदानीं कोऽपि आगत्य चर्चां न करोति। अभी कोई नेशनल चैनल मध्ये इसमें संस्कृत में इस विषय में चर्चा नहीं हो रहा है। कारणं ते ज्ञातवन्तः अत्र किमपि अस्ति इति। तद् इतोपि अग्रे अस्माभिः नेतव्यमिति संस्कृतविश्वविद्यालयानां संस्कृतज्ञानां तद् दायित्वं। यदा अहम् एकवारं स्मरामि, 5-6 वर्षेभ्यः पूर्वम् एतस्मिन् विषये बेङ्गलूरु मध्ये एका कार्यशाला प्रवृत्ता। तत्र एवम् आसीत्, केचन आयुर्वेदवैद्याः मैनुस्क्रिप्ट् स्वीकृत्य
तस्य विशदया अध्ययनं कर्तुम् उपविष्टाः। परन्तु इदानीं समस्या का इत्युक्ते आयुर्वेदवैद्याः संस्कृतं न जानन्ति। ते नवीन मैनुस्क्रिप्ट् तेषां हस्ते गच्छन्ति, ते किमपि कर्तुं न शक्नुवन्ति। ते किं कृतवन्तः, तत्र संस्कृतज्ञानपि आहूतवन्तः, संस्कृत स्कालर्स् आगतवन्तः। ते अपि कुत्रचित् दुर्बलाः, कारणं बहूनां मैनुस्क्रिप्ट् लिपि समस्या भवति। अर्थात तत्र देवनागरी इति सर्वत्र न भवति, वट्टेळुत्त् कोलेळुत्त् इत्यादि इत्यादि भिन्न भिन्न लिपयः सन्ति। लिपितज्ञानपि आहूतवन्तः। एते त्रिगणत्रयम् एतत् आगतवन्तः। लिपितज्ञाः, संस्कृतज्ञाः, वैद्याः एकस्य पुस्तकस्य 7 दिनानि उपविश्य एकस्य पुस्तकस्य एकस्य अध्यायस्य विशकलनं जातं। तर्हि भवन्तः जानन्तु कति विज्ञानसम्बन्धी लक्षशः अस्माकं हस्तलिखितग्रन्थाः सन्ति, तेषां पूर्णतया डिकोडिङ्ग् इति वा तस्य किं वदामः, तस्य विशकलनं तत्र किमस्ति इति कियान् कालः भवति। तर्हि एतत् चिन्तयामः चेत् वस्तुतः रात्रौ निद्रा न भवति, कारण अस्माकं जन्मनि न भवति यत्। परन्तु इदानीमेव वयम् आरम्भं कुर्मः, अग्रे किञ्चित् कालानन्तरं तत्र परिवर्तनं कर्तुं कारयितुं वयं शक्नुमः। तत्रापि पथप्रदर्शकाः, मार्गदर्शकाः संस्कृतविश्वविद्यालयाः एव भवेयुः इति अहम् अत्र चिन्तयामि। नेक्स्ट्, सुब्रह्मण्यं महोदयस्य कथने एकः लघुशब्दः आगतः, तं शब्दं स्वीकृत्य एकं वाक्यं वक्तुम् इच्छामि। भारते कालगणना विषये अस्माकं महती परंपरा, कालः, तिथि, नक्षत्र सर्वं कुत्र किं वयं न जानीमः तस्मिन् विषये। परन्तु महोदयः कैलेंडर विषये उक्तवान्, भारतस्य कैलेंडर नास्ति इदानीमपि। अस्माकम् औद्योगिक कैलेंडर यदस्ति तद् भारतीय कालगणनानुसारं नास्ति, तद् ग्रिगोरियन् कैलेंडर अस्ति। यदा स्वतन्त्रतानन्तरं राष्ट्रीय पक्षी अभवत्, राष्ट्रीय मृग अभवत्, राष्ट्रध्वजम् अभवत्, राष्ट्रगीतम् अभवत्, किमर्थम् अस्माकं राष्ट्रीय कैलेंडर नास्ति? कैलेंडर किमर्थं नास्ति? राष्ट्रीय कैलेंडर इदानीमपि रविवासरः, संडे हालिडे। किमर्थम् अस्माकं, यदा अस्माकं शास्त्रीय पद्धतिः अस्ति कैलेंडर निर्माणस्य, कालनिर्माणस्य, कालस्य विषये यदा द्रव्यरूपेणापि चिन्तितवन्तः वयम्, अनन्तरं प्राक्टिकल् कालः इति विषयेपि यदा नाडी इत्यादि इत्यादि वयं पठितवन्तः, परन्तु अस्माकं कैलेंडर नास्ति। तर्हि भवतां पुरतः एक उत्तमवार्ता, तस्मिन् विषयेपि एक उत्तमम् अभियानम्, आन्दोलनम् आरब्धं महाकालस्य नगर्याम् उज्जयिन्यां भारतीय राष्ट्रीय कैलेंडर इति विषये इदानीं राष्ट्रीय शोधसङ्गोष्ठी जाता। तदा महती चर्चा तत्र जाता। इदानीं पूर्ण भारते दिल्ली, कोलकाता, मुम्बै, अनन्तरं चेन्नै, बेङ्गलूरु मध्ये तस्य कर्टन् रैसर् प्रोग्राम्स् अभवत्। इदानीं समग्र भारते इदानीं तादृशम् आन्दोलनं जायमानम् अस्ति, भारतस्य स्वतन्त्र कैलेंडर भवेत् इति। कारण वयं कालगणना विषये समर्थाः, तर्हि किमर्थम् अस्माकं कैलेंडर नास्ति? तर्हि तादृश विषयेपि इदानीम् एका चर्चा जाता इति अहं भवतां पुरतः एतद् उपस्थापयितुम् इच्छामि। अद्य अस्माकं मित्रं सूर्यनारायणेन अत्र भवितव्यम् आसीत्, IKS कोऑर्डिनेटर अस्ति। वस्तुतः भारतीय ज्ञानपरम्परा इति विषये भवन्तः जानन्ति, तस्मिन् विषये एकवाक्येन वदामि। AICT अन्तर्गत IKS मध्ये इदानीं बहुविध प्रोजेक्ट्स् ते स्वीकुर्वन्तः सन्ति, भवन्तः जानन्ति। तर्हि अस्माकम् इदानीं दायित्वमस्ति, विज्ञानसम्बन्धी विषयाणाम् अस्माभिः तत्र अत्यधिकप्रमाणेन अस्माभिः तत्र विषयाः स्थापनीयाः। तद् वस्तुतः तैः अत्र यदि अद्य तेषाम् आगमनम् आसीत् ते वदन्ति स्म, परन्तु इदानीं ते अत्र न सन्ति इति कृत्वा अहं वदामि। तदपि अस्माकम् एकं दायित्वम्। IKS इति केन्द्रसर्वकारस्य यद् नवीन एक सेक्शन् यद् आरब्धमस्ति, तस्य विनियोगः, उपयोगः अस्माभिः करणीयः। तत् उपयुज्य इदानीं ज्ञानविज्ञानादीनाम् एतद् बहिरानयितुं वयं प्रयत्नं कुर्मः। सो बालसाहित्यादि निर्माणम् NCT इत्यादिकं कुर्वन्ति। वयम् अस्माकं बालकानां हीरोस् भवन्ति, बैट्मैन, स्पाइडरमैन इत्यादिकम्। एतेषां तत् परिवर्तनं कृत्वा हनुमान् इति तादृश हीरोस् भवन्ति अग्रकाले, तदर्थम् इदानीं परिवर्तनं करणीयं। तर्हि NCT इत्यादिकं कुर्वन्ति, ते वर्धमानाः भवन्ति, ते अग्रे आगच्छन्ति चेत् तेषां पुरतः स्थापयितुं भारतस्य विज्ञानपरम्परायाः विषये सालिड् कार्यं भवितव्यमस्ति। तत् सालिड् कार्यं करणीयम् अस्माभिः। एतावत् पर्यन्तं वयं विमानं चालितवन्तः, एतत् अस्माकं एतत् सर्वं कथासु कहानी के लिए ठीक है, परंतु अभी हमें सॉलिडली हमारे इसमें से आज के मानवता के लिए प्रयोजन किससे होगा, ऐसे विषयों को सामने लाना पड़ेगा। उस दृष्टि से हमें काम करना पड़ेगा। कहानियों में रमण करने का कालखंड तो खत्म हो गया, अभी वी हैव टू वर्क।
इति कालखण्डः आगतः। तर्हि तस्मिन् विषये अहं भवतां पुरतः एकवारं सूचयामि। अनन्तरम् अन्तिमं मम एतदस्ति, यदा विश्वविद्यालयेषु अन्यत्र यदा भवतां नवाचारविषयकं यत्किमपि अस्ति, इदानीं समस्या का इत्युक्ते कुत्र किं चलति इति शेरिङ्ग् बहु न्यूनं भवति। तेन कारणेन अहं संस्कृतकुलपतीनां समवायः इति अस्ति, तस्य समन्वयकः अपि अस्मि। तर्हि सर्वदा एषा एका चर्चा भवति, संस्कृत क्षेत्रे किं चलति कुत्र कुत्र इति एकवारं शेरिङ्ग् भवति, अथवा भवतां नवीनाः विचाराः भवन्ति, तत् कृपया भवन्तः सूचयन्तु भवतां कुलपतिद्वारा अथवा भवतां ज्येष्ठैः द्वारा। तर्हि वयं तत्रापि चर्चां कुर्मः, तस्य शेरिङ्ग् कुर्मः, सर्वत्र तस्मिन् विषये वयं तादृशान् विषयान् आनेतुं वयं प्रयत्नं कुर्मः। तदर्थमपि अहं भवतां साहाय्यम्, अनन्तरं भवतां किञ्चित् तस्मिन् विषये किञ्चित् जागरूकताम् अहं प्रार्थयामि अस्मिन् सन्दर्भे। अनन्तरम् एतावदेव तत्र अहं वक्तुमिच्छामि। भारतीयविज्ञानपरम्परा इति विषये अत्र ये उपस्थापितवन्तः तेभ्यः तेषां विषये ते स्वस्वक्षेत्रे ते सम्यकेव ते उपस्थापितवन्तः, वयमपि तस्य आस्वादनं कृतवन्तः। एतेन अस्माकं मनसि या काचित् प्रेरणा भवेत्, सा प्रेरणा एतादृशी स्यात्, भारतीयविज्ञानस्य इतोपि वयम् अग्रे तस्य किं वदामः जनानाम् उपकारकरूपेण तत् कथं वयम् आनयितुं शक्नुमः सामान्यजनानां कृते इति तादृशरीत्या चिन्तयामः। तदर्थं भवतु एतत् सत्रम् इति आशास्य मम वाक्यद्वयम् अत्र समापयामि। जयतु संस्कृतं, जयतु भारतम्। धन्यवादाः अध्यक्षवर्येभ्यः। सम्प्रति धन्यवादान्